कामेश्वरीस्तुतिः। युधिष्ठिर उवाच। नमस्ते परमेशानि ब्रह्मरूपे सनातनि सुरासुरजगद्वन्दे कामेश्वरि नमोऽस्तु ते। न ते प्रभावं जानन्ति ब्रह्माद्यास्त्रिदशेश्वरः प्रसीद जगतामाद्ये कामेश्वरि नमोऽस्तु ते। अनादिपरमा विद्या देहिनां देहधारिणी त्वमेवासि जगद्वन्दे कामेश्वरि नमोऽस्तु ते। त्वं बीजं सर्वभूतानां त्वं बुद्धिश्चेतना धृतिः त्वं प्रबोधश्च निद्रा च कामेश्वरि नमोऽस्तु ते। त्वमाराध्या महेशापि कृतकृत्यं हि मन्यते आत्मानं परमात्मापि कामेश्वरि नमोऽस्तु ते। ध्रुवितवृतसंहर्ति पापपुण्यफलप्रदे लोकानां तापसंहर्ति कामेश्वरि नमोऽस्तु ते। त्वमेका सर्वलोकानां सृष्टिस्थित्यन्तकारिणी करालवदने काली कामेश्वरि नमोऽस्तु ते। प्रपन्नार्तिहरे मातः सुप्रसन्नमुखाम्बुजे प्रसीद परमे पूर्णे कामेश्वरि नमोऽस्तु ते। त्वामाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते जगतां त्रिजगद्धात्री कामेश्वरि नमोऽस्तु ते। शुद्धज्ञानमये पूर्णे प्रकृतिसृष्टिभाविनी त्वमेव मातर्विश्वेशी कामेश्वरि नमोऽस्तु ते। इति श्रीमहाभागवते महापुराणे युधिष्ठिरकृता कामेश्वरी स्तुतिः सम्पूर्णा।